अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। वरिष्ठ भाजपा नेता अथ गृहमन्त्री अमित शाहः बिहारयात्राक्रमे पटनानगरं सम्प्राप्तः। आगामि विधानसभा निर्वाचनपरे रणनीतिविषये भाजपा इत्येतस्य दलस्य पदाधिकारिभिः समं तावत् भवेत् उपवेशनम्। रक्षामंत्री राजनाथ सिंह विकसित भारत इत्येतदभियानमालक्ष्य आयोज्यमानस्य द्विदिवसीय सम्मेलनस्य मंथन इत्याख्यस्य नवदिल्ल्यां कुर्यात् उद्घाटनम्। 47-द्विसहस्रतमवर्षं यावत् देशः विकसितः स्यात् एतस्मिन् विषये रणनीतिकप्रारूपमालक्ष्य समाचर्येत चर्चा। भारतेन अफगानिस्तानदेशे शान्तिस्थैर्यविकाससंवर्धनाय पुनः प्रकटिता स्वीया प्रतिबद्धता। संयुक्तराष्ट्रमञ्चे मानवसहायता प्रदानपरासु प्राथमिकतासु प्रदत्तं बलं भारतपक्षतः। संयुक्तराज्यामेरिकीयेन फेडरल रिजर्व इति कोशेन ऐषमः प्रथमं तावत् कुसीदमित्यां कृतापचितिः। 25 अपचितिकारणात् वाणिज्यिककरदुष्प्रभाविता महार्घता साम्प्रतं तत्र कथञ्चित् नियन्त्रणे आगता स्यात्। अथ क्रिकेट क्रीडायां भारतीय महिलादलेन द्वितीयैकदिवसीये द्वन्द्वे 2.5 धावनाङ्कैः ऑस्ट्रेलियादलं पराजितम्। स्पर्धात्रयात्मिकी श्रृङ्खला साम्प्रतं समत्वस्थित्याम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी मध्यप्रदेशस्य धार जनपदात् महिलाभ्यः बालेभ्यः च राष्ट्रस्तरीयस्य स्वास्थ्याभियानस्य शुभारम्भं विहितवान्। स्वस्था नारी शक्तः च परिवारः इत्येतस्य अभियानस्य अन्तर्गतम् अधिदेशं लक्षाधिकस्वास्थ्यशिबिराणां स्थापना विधास्यते। सेप्टेम्बर् मासस्य 17 दिनाङ्कतः आरभ्य अक्टोबर् मासस्य 2 दिनाङ्कं यावत् देशस्य आयुष्मान आरोग्य इत्याख्येषु मन्दिरेषु, सामुदायिकस्वास्थ्यकेन्द्रेषु, जनपदचिकित्सालयेषु अथ अन्येषु अपि प्राशासनिकस्वास्थ्यसुविधासु स्वास्थ्यशिबिराणां समायोजनं भविष्यति। तत्रैव प्रधानमन्त्री मोदी अष्टमराष्ट्रियपोषणमासस्य अपि शुभारम्भं विहितवान्। एषः पोषणमासः सेप्टेम्बर् मासस्य 17 दिनाङ्कतः एव अक्टोबर् मासस्य 16 दिनाङ्कं यावत् प्रवर्तयिष्यते। प्रधानमन्त्री उक्तवान् यत् मातरः परिवारकेन्द्रत्वेन भवन्ति, अतः तासां स्वास्थ्यसुरक्षायै एतदभियानं महत्वपूर्णं सेत्स्यति इति। तावत् प्रधानमन्त्री आदिकर्मयोग्याभियानमपि आरब्धवान्। एतदभियानं जनजातीयबहुलेषु 1 लक्ष ग्रामेषु सम्यक् परिवर्तनं समानेष्यति। हैदराबादस्य निजामशासनात् मुक्तेः अथ भारतस्य अभिन्नाङ्गत्वेन एतस्य योजनस्य ऐतिहासिकं घटनाक्रमम् आश्रित्य प्रधानमन्त्री नरेन्द्र मोदी ह्यः सरदार वल्लभभाई पटेलवर्यस्य योगदानं सश्रद्धं स्मृतवान्। प्रधानमन्त्री उक्तवान् यत् सरदार पटेलवर्येण तस्मिन् समये भारतीयं गौरवं पुनः स्थापितमासीत् इति। स च ऐतिहासिकः दिवसः सेप्टेम्बर् मासस्य 17 दिनाङ्कः इति। वस्तुतः अस्मदीयप्रशासनेन एव दिनाङ्कविशेषः एषः मुक्तिदिवसोत्सवत्वेन ख्यापितः आसीत्। प्राक्कालिकानि प्रशासनानि तु स्वातन्त्र्यार्जनात् वर्षदशकेभ्यः पश्चादपि एतस्य दिवसस्य ऐतिहासिकं महत्त्वं सर्वथा उपेक्षितमासीत् इति। भारतीय जनता पार्टी इत्येतस्य वरिष्ठः नेता केन्द्रीय गृहमन्त्री च अमित शाहः ऐषमः बिहार विधानसभा निर्वाचनपराः सज्जताः समीक्षितुं गतदिने पटनानगरं सम्प्राप्तः। तत्र असौ आगामि विधानसभा निर्वाचनपरे रणनीतिविषये भाजपा इत्येतस्य दलस्य पदाधिकारिभिः समम् उपवेशनमपि कुर्यात्। सेवापरस्य पक्षस्य नाम 15 दिवसीयावधेः समये केन्द्रप्रशासनेन दिल्लीजनेभ्यः महनीयमुपायनं प्रदत्तमस्ति। केन्द्रीय गृहमन्त्री अमित शाहः दिल्ल्याम् 1,100 आयुष्मान आरोग्य इत्याख्यानि मन्दिराणि जनतायै समर्पितवान्। गृहमन्त्रिणः अमित शाहस्य विशिष्टोपस्थित्यां कार्यक्रमस्य एतस्य आयोजनं दिल्ल्याः त्यागराज क्रीडाङ्गणे अभवत्, यत्र दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता अपि गृहमन्त्रिणा अमित शाहेन सह उपस्थिता दृष्टिङ्गता।
पटनोच्चन्यायालयेन बिहार कांग्रेस इत्येतस्य दलस्य AI वीडियो इति कृत्रिमबुद्धिमत्ता निर्मितस्य दृश्याङ्कनस्य प्रकरणे निर्णयः श्रावितः अस्ति। एतदनु न्यायालयेन कांग्रेस द्वारा प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अथ तदीयं मातरम् अभिलक्ष्य निर्मितं कृत्रिमबुद्धिमत्तापरं दृश्याङ्कनं सर्वेभ्यः सामाजिकमञ्चेभ्यः अपसारणाय आदेशः प्रदत्तः अस्ति। एषः निर्णयः पटनोच्चन्यायालयस्य कार्यकारी मुख्यन्यायाधीशस्य PB बजन्तरी इत्येतस्य पीठेन प्रकरणमालक्ष्य आचरिते वादश्रवणावधौ श्रावितः। रक्षामन्त्री राजनाथ सिंहः विकसित भारत इत्येतदभियानमालक्ष्य आयोज्यमानस्य द्विदिवसीयसम्मेलनस्य मन्थन इत्याख्यस्य नवदिल्ल्याम् उद्घाटनं कुर्यात्। रक्षा संपदा महानिदेशालयद्वारा आयोज्यमानस्य एतस्य सम्मेलनस्य विषयः अस्ति विकसित भारत एट 2047 इत्येतदर्थं रणनीतिककार्ययोजना इति। अत्र सम्मेलने 47-उत्तर-2000 यावत् देशः कथं विकसितः स्यात् एतस्मिन् विषये रणनीतिकप्रारूपम् आलक्ष्य चर्चा अपि समाचर्येत। सूचना प्रसारण मंत्री अश्विनी वैष्णवः गतदिने डीडी नेशनल डीडी न्यूज इत्येतेन सञ्चारवाहिनीद्वयेन निर्मितानां कार्यक्रमाणां विशेषशृङ्खलां समारब्धवान्। एषः कार्यक्रमः सेवापर्वणः अन्तर्गतं नवदिल्लीस्थिते राष्ट्रियजनसञ्चारकेन्द्रे आयोजितः अभवत्। अत्रावसरे अश्विनी वैष्णवः उक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी राजनीत्याम् अभिनवां रेखाम् अंकितवान् इति। तदीयस्वरूपे देशेन एकम् अद्भुतं नेतृत्वं प्राप्तमस्ति इत्यपि अश्विनी वैष्णवस्य वक्तव्यम्। लोकसभायाः अध्यक्षः ओम बिरला हरिद्वारस्थिते देवसंस्कृति विश्वविद्यालये फेथ एंड फ्यूचर इंटीग्रेटिंग AI विद स्पिरिचुअलिटी इत्येतस्मिन् विषये अनतिचिरमेव समायोजितस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्घाटनं विहितवान्। अत्रावसरे ओम बिरला कथितवान् यत् AI इत्यस्य नाम कृत्रिमबुद्धिमत्तायाः माध्यमेन सदैव मानवतायाः सेवा भवेत्। कृत्रिमबुद्धिमत्ता मानवनियन्त्रणस्य साधनं तावत् न भवेत्। एतदर्थं प्रयत्नः विधेयः। लोकसभायाः अध्यक्षः आशाम् अभिव्यक्तवान् यत् एतेन सम्मेलनेन आध्यात्मिकतायाः आधुनिकप्रगतेः मध्ये सार्थकः विश्वस्तरीयः संवादः समारभेत, येन मानवतायै नीतिसमन्वितभविष्यपरः मार्गः च प्रशस्तः भवेत्। अत्रावसरे उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्यसौ अथ अन्ये गणमान्याः जनाः अपि उपस्थिताः अभवन्। संस्कृतानुरागिभ्यः जनेभ्यः नास्ति प्रच्छन्नमेतद् यत् न केवलं भारते प्रत्युत वैदेशिकेषु स्थलेषु अपि संस्कृतम् अधिगन्तुं विशेषतः सम्भाषणकौशलं समर्जितुं कार्यशालादीनां समायोजनं विधीयते इति। एतस्मिन् क्रमे एव अचिरात् चतुस्सप्ताहात्मकः अन्ताराष्ट्रियः संस्कृतसम्भाषणपाठ्यक्रमः जर्मनी देशस्य लाइप्जिग् विश्वविद्यालयस्य भारतीय विद्या मध्यैशिया विद्याध्ययनसंस्थाने अनुष्ठितं गतः। पाठ्यक्रमे एतस्मिन् जर्मनी, स्पेन्, इटली, हांगकांग, दक्षिण कोरिया, जापान, ब्रिटेन इत्येतेभ्यः 7 देशेभ्यः 11 प्रतिभागिनः भागं गृहीत्वा प्रायः मासं यावत् संस्कृतसम्भाषणस्य सुमधुराणां सुभाषितानां संस्कृतगीतानां छन्दसां च अभ्यासं विहितवन्तः। एतस्य संस्कृतपाठ्यक्रमविशेषस्य प्रतिभागिनः तावत् कार्यशालायाः एतस्याः समापनावसरे स्वानुभवपरान् विचारान् ससंस्कृतमेव उपस्थापितवन्तः। यदि कश्चित् सम्भाषणसंस्कृते पठितुम् उद्यमं करोति तर्हि तस्य शास्त्रीयसंस्कृतपठनं कुशलत्वं भजते। संक्षेपेण सम्भाषणसंस्कृतम् अधीत्य सः संस्कृते उत्तमः पाठकः भवति। अत एव भोः विद्वांसः भवन्तः आचार्य सदानन्ददासस्य संभाषण संस्कृत पाठ्यक्रमे सम्मिलिताः भवेयुः। कोटिशो धन्यवादः। सम्भाषणेन मम भाषाया ग्रहणं वर्तते, केवलं भारतेन न प्राप्यते। निश्चयेन सम्भाषण संस्कृत पाठ्यक्रमेण संस्कृतभाषाया ग्रहणं वर्धितम्। अहम् आचार्याय धन्यवादं ज्ञापयामि। संस्थानस्य समस्त सहायकेभ्यः कृतज्ञतां ज्ञापयामि। मम सहपाठिभ्यः अपि धन्यवादं वक्तुम् इच्छामि।
येषां सहायेन सम्भाषणसंस्कृत अध्ययनार्थम् अयं पाठ्यक्रमः सर्वेषां कृते सरलः सिद्धः च भवति। वस्तुतः एते सप्तदेशसम्बद्धाः 11 प्रतिभागिनः सुललितानि सुभाषितानि मधुराणि संस्कृतगीतानि अपि अभ्यस्तवन्तः। तावत् शृण्वन्तु भवन्तः। कार्यं करोमि न हि चारुतरं करोमि यदा करोमि यदि चारुतरं करोमि भूपालमौलिमणिमण्डितपादपीठा एषः सङ्घकवयामि वयामि यामि। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भक्तिरूपेण संस्थिता। ज्ञातव्यमस्ति यत् प्रतिवर्षमिव ऐषमः अपि अन्ताराष्ट्रियपाठ्यक्रमः एषः लैप्जिग् विश्वविद्यालयस्य संस्कृताचार्येण डॉक्टर सदानंद दासेन अध्यापितः। संस्कृतस्य तन्माहात्म्यस्य च सर्वतः अभ्युपगमः विविधक्षेत्रीयेषु दरीदृश्यते। नवशिक्षानीतिः भारतीयज्ञानपरम्परा अन्तर्वैषयिकी अध्ययनाध्यापनसरणिः इत्येतासां संवर्धनेन सह विज्ञानवाणिज्यादिसम्बद्धाः संस्थाः साम्प्रतं विशेषतः संस्कृतस्य संस्कृतविदुषां च सम्माननं कुर्वत्यः आलक्ष्यन्ते। एतस्मिन्नेव क्रमे डेल्ही स्कूल ऑफ प्रोफेशनल स्टडीज एंड रिसर्च इत्येतेन हि वाणिज्यक्षेत्रसम्बद्धेन संस्थानेन गुरुकीर्त्याख्ये कार्यक्रमे श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकवर्यः सत्कृतः। असौ उत्कृष्ट शैक्षणिक योगदानाय प्रकृष्ट शोधकार्य संपादनाय अथ विशिष्ट प्राशासनिक नेतृत्वाय च आजीवनोपलब्ध्यलङ्करणेन एतेन संस्थान विशेषेण सभाजितः। भारतेन अफगानिस्तान देशे संयुक्त राष्ट्र सहायता अभियाने शांति स्थिरता विकास संवर्धनम् उद्दिश्य स्वीया प्रतिबद्धता पुनः प्रकटिता अस्ति। संयुक्त राष्ट्र सुरक्षा परिषदः अफगानिस्तान विषये त्रैमासिक सम्मेलनं सम्बोधयन् संयुक्त राष्ट्रमञ्चे भारतस्य स्थायी प्रतिनिधिभूतः पर्वथनेनी हरीशः प्रतिपादितवान् यत् अफगानिस्तान देशे मानव सहायता प्रदानपरासु प्राथमिकतासु भारतपक्षतः बलं प्रदीयमानमस्ति इति। संयुक्त राज्य अमेरिकीयेन फेडरल रिजर्व इति कोशेन ऐषमः प्रथमं तावत् कुसीदमित्याम् अपचितिः विहिता अस्ति। एतन्निर्णयानुसारं 25 अपचितिकारणात् तत्र वाणिज्यिककर दुष्प्रभाविता महार्घता साम्प्रतं कथञ्चित् नियन्त्रणे आगता स्यात् इति समाकल्यमानमस्ति। क्रीडावार्तासु क्रिकेट क्रीडायां भारतीय महिला दलेन द्वितीयैकदिवसीये द्वन्द्वे 2.1 धावनाङ्कैः ऑस्ट्रेलिया दलं पराजितम्। एतदनन्तरं स्पर्धात्रयात्मिकी श्रृङ्खला तावत् साम्प्रतं समत्वस्थित्यां सम्प्राप्ता अस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।